चरकसंहिता चिकित्सास्थानम् 21ोऽध्यायः। विसर्पचिकित्सितम्। अथातो विसर्पचिकित्सितं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। कैलासे किन्नराकीर्णे बहुप्रस्रवणौषधे पादपैर्विविधैः स्निग्धैर्नित्यं कुसुमसम्पदा। वमद्भिर्मधुरान् गन्धान् सर्वतः स्वभ्यलङ्कृते विहरन्तैजितात्मानमात्रेयं ऋषिवन्दितम्। महर्षिभिः परिवृतं सर्वभूतहिते रतम् अग्निवेशो गुरुं काले विनयादिदमुक्तवान्। भगवन् दारुणं रोगमाशीविषविषोपमं विसर्पन्तं शरीरेषु देहिनामुपलक्ष्ये। सहसैव नरास्तेन परीताः शीघ्रकारिणा विनश्यन्त्यनुपक्रान्तास्तत्र न संशयो महान्। स नाम्ना केन विज्ञेयः संज्ञितः केन हेतुना कतिभेदः कियद्धातुः किन्निदानः किमाश्रयः। सुखसाध्यः कृच्छ्रसाध्यो ज्ञेयो यश्चानुपक्रमः। कथं कैर्लक्षणैः किंच भगवन् तस्य भेषजम्। तदग्निवेशस्य वचः श्रुत्वात्रेयः पुनर्वसुः यथावदखिलं सर्वं प्रोवाच मुनिसत्तमः। विविधं सर्पति यतो विसर्पस्तेन सस्मृतः परिसर्पोऽथवा नाम्ना सर्वतः परिसर्पणात्। स च सप्तविधो दोषैर्विज्ञेयः सप्तधातुकः पृथक्त्रयस्त्रिभिश्चैको विसर्पो द्वन्द्वजास्त्रयः। वातिकः पैत्तिकश्चैव कफजः सान्निपातिकः। चत्वार एते विसर्पा वक्ष्यन्ते द्वन्द्वजास्त्रयः। आग्नेयो वातपित्ताभ्यां ग्रन्थाख्यः कफवातजः। यस्तु कर्दमको घोरः स पित्तकफसम्भवः। रक्तं लसिका त्वं मांसं दूष्यन् दोषास्त्रयो मलाः। विसर्पाणां समुत्पत्तौ विज्ञेयाः सप्तधातवः। लवणाम्लकटूष्णानां रसानामतिसेवनात् दध्यम्लमस्तु शुक्तानां सुरासौवीरकस्य च व्यापन्नबहुमद्योष्णरागषाडवसेवनात् शाकानां हरितानां च सेवनाच्च विदाहिनाम्। कूर्चिकानां किलाटानां सेवनान्मन्दकस्य च दध्नः शाण्डाकिपूर्वाणामासुतानां च सेवनात्। तिलमाशकुलत्थानां तैलानां पैष्टिकस्य च ग्राम्यानूपौदकानां च मांसानाल्लशुनस्य च प्रक्लिन्नानामसात्म्यानां विरुद्धानां च सेवनात्। अत्यादानाद्दिवास्वप्नादजीर्णाध्यशनात् क्षतात् क्षतबन्धप्रपतनात् घर्मकर्मातिसेवनात् विषवाताग्निदोषाच्च विसर्पाणां समुद्भवः। एतैर्निदानैर्व्यामिश्रैः कुपिता मारुतादयः दूष्यान् सन्दूष्य रक्तादीन् विसर्पन्त्यहिताशिनाम्। बहिश्रितः श्रितश्चान्तस्तथा चोभयसंश्रितः विसर्पो बलमेतेषां ज्ञेयं गुरुयथोत्तरम्। बहिर्मार्गाश्रितं साध्यमसाध्यमुभयाश्रितं विसर्पन् दारुणं विद्यात् सुकृच्छ्रन्त्वन्तराश्रयम्। अन्तः प्रकुपिता दोषा विसर्पन्त्यन्तराश्रये बहिर्बहिः प्रकुपिताः सर्वत्रोभयसंश्रिताः। मर्मोपघातात् सम्मोहादयनानां विघट्टनात् तृष्णातियोगाद्वेगानां विषमाणां प्रवर्तनात्। विद्याद्विसर्पमन्तर्जम् आशुचाग्निबलक्षयात् अतो विपर्ययाद् बाह्यमन्यैर्विद्यात् स्वलक्षणैः।
यस्य सर्वाणि लिङ्गानि बलवद्यस्य कारणं यस्य चोपद्रवाः कष्टा मर्मगो यश्च हन्ति सः रूक्षोष्णैः केवलो वायुः पूरणैर्वा समावृतः प्रदुष्टो दूषयन् दूष्यान् विसर्पति यथा बलम् तस्य रूपाणि भ्रमदवथु पिपासा निस्तोद शूलाङ्गमर्दोद्वेष्टन कम्पज्वर तमक कासास्थि सन्धिभेद विश्लेषण वेपनारोचकाविपाकाश्चक्षुषोराकुलत्वमस्रागमनं पिपीलिकासञ्चार इव चाङ्गेषु यस्मिंश्चावकाशे विसर्पो विसर्पति सोऽवकाशः श्यावारुणाभासः श्वयथुमान् निस्तोदभेदशूलायामसङ्कोचहर्षस्फुरणैरतिमात्रं प्रपीड्यते अनुपक्रान्तश्चोपचीयते शीघ्रभेदैः स्फोटकैस्तनुभिररुणाभैः शावैर्वा तनुविशदारुणाल्पास्रावैः विबद्धवातमूत्रपुरीषश्च भवति निदानोक्तानि चास्य नोपशेरते विपरीतानि चोपशेरत इति वातविसर्पः पित्तमुष्णोपचारेण विदाह्यम्लाशनैश्चितं दूष्यान् सन्दूष्य धमनीः पूरयन् वै विसर्पति तस्य रूपाणि ज्वरस्तृष्णामूर्च्छा मोहश्छर्दिररोचकोऽङ्गभेदः स्वेदोऽतिमात्रमन्तर्दाहः प्रलापः शिरोरुक् चक्षुषोराकुलत्वमस्वप्नमरतिर्भ्रमः शीतवातवारितर्षोऽतिमात्रं हरितहारिद्रनेत्रमूत्रवर्चस्त्वं हरितहारिद्ररूपदर्शनैः च यस्मिंश्चावकाशे विसर्पोऽनुसर्पति सोऽवकाशस्ताम्रहरितहारिद्र नीलकृष्णरक्तानां वर्णानाम् अन्यतमं पुष्यति सोत्सेधैश्चातिमात्रं दाहसंभेदनपरीतैः स्फोटकैरुपचीयते तुल्यवर्णास्रावैश्चिरपाकैश्च निदानोक्तानि चास्य नोपशेरते विपरीतानि चोपशेरत इति पित्तविसर्पः स्वाद्वम्ललवणस्निग्धगुर्वन्नस्वप्नसञ्चितः कफः सन्दूषयन् दूष्यान् कृच्छ्रमङ्गे विसर्पति तस्य रूपाणि शीतकः शीतज्वरो गौरवन्निद्रा तन्द्रारोचको मधुरास्यत्वमास्योपलेपो निष्ठीविका छर्दिरालस्यं स्थैमित्यमग्निनाशो दौर्बल्यं च यस्मिंश्चावकाशे विसर्पोऽनुसर्पति सोऽवकाशः श्वयथुमान् पाण्डुर्नातिरक्तः स्नेहसुप्तिस्तम्भगौरवैरन्वितोऽल्पवेदनः कृच्छ्रपाकैश्चिरकारिभिर्बहुलत्वगुपलेपैः स्फोटैः श्वेतपाण्डुभिरनुबध्यते प्रभिन्नस्तु श्वेतं पिच्छिलं तन्तुमद्घनमनुबद्धं स्निग्धमास्रावं स्रवति ऊर्ध्वं च गुरुभिः स्थिरैर्जालावततैः स्निग्धैर्बहुलत्वगुपलेपैर्वर्णैरनुबध्यतेऽनुषङ्गी च भवति श्वेतनखनयनवदनत्वं मूत्रवर्चस्त्वं निदानोक्तानि चास्य नोपशेरते विपरीतानि चोपशेरत इति श्लेष्मविसर्पः वातपित्तं प्रकुपितमतिमात्रं स्वहेतुभिः परस्परं लब्धबलं दहद्गात्रं विसर्पति तदुपतापादातुरः सर्वशरीरमङ्गारैरिवाकीर्यमाणं मन्यते छर्द्यतिसारमूर्च्छा दाहमोह ज्वरतमकारोचकास्थिसन्धिभेद तृष्णाविपाकाङ्गभेदादिभिश्चाभिभूयते यं यं चावकाशं विसर्पोऽनुसर्पति सोऽवकाशः शान्ताङ्गारप्रकाशोऽतिरक्तो वा भवति अग्निदग्धप्रकारैश्च स्फोटैरुपचीयते
स शीघ्रगत्वादाश्वेव मर्मानुसारी भवति। मर्मणि चोपतप्ते पवनोऽतिबलो भिनत्यङ्गान्यतिमात्रं प्रमोहयति संज्ञां हिक्काश्वासौ जनयति नाशयति निद्रां। स नष्टनिद्रः प्रमूढसंज्ञो व्यथितचेता न क्वचन सुखमुपलभते। अरतिपरीतः स्थानादासनाच्छय्यां क्रान्तुमिच्छति। क्लिष्टभूयिष्ठश्चाशु निद्रां भजति। दुर्बलो दुःखप्रबोधश्च भवति। तमेवंविधमग्निविसर्पपरीतमचिकित्स्यं विद्यात्। कफपित्तं प्रकुपितं बलवत् स्वेन हेतुना विसर्पत्येकदेशे तु प्रक्लेदयति देहिनम्। तद्विकाराः शीतज्वरः शिरोगुरुत्वं दाहः स्थैमित्यमङ्गावसदनं निद्रा तन्द्रा मोहोन्नद्वेषः प्रलापोऽग्निनाशो दौर्बल्यमस्थिभेदो मूर्च्छा पिपासा स्रोतसां प्रलेपो जाड्यमिन्द्रियाणां प्रायोपवेशनमङ्गविक्षेपोऽङ्गमर्दोरतिरौत्सुक्यै चोपजायते। प्रायश्चामाशये विसर्पत्यलसक एकदेशग्राही च यस्मिंश्चावकाशे विसर्पो विसर्पति सोऽवकाशो रक्तपीतपाण्डुपिडकावकीर्ण इव मेचकाभः कालो मलिनः स्निग्धो बहुष्मा गुरुः स्तिमितवेदनः श्वयथुमान् गम्भीरपाको निरास्रावः शीघ्रक्लेदः स्विन्नक्लिन्नपूतिमांसत्वक् क्रमेणाल्परुक् परामृष्टोऽवदीर्यते। कर्दम इवावपीडितोऽन्तरं प्रयच्छत्युपक्लिन्नपूतिमांसत्यागी शिरास्नायुसन्दर्शी कुणपगन्धी च भवति संज्ञा स्मृतिहन्ता च। तं कर्दमविसर्पपरीतमचिकित्स्यं विद्यात्। स्थिरगुरुकठिनमधुरशीतस्निग्धान्नपानाभिष्यन्दिसेविनामव्यायामादिसेविनाम् अप्रतिकर्मशीलानां श्लेष्मा वायुश्च प्रकोपमापद्यते। तावुभौ दुष्टप्रवृद्धावतिबलौ प्रदूष्य दूष्यान् विसर्पाय कल्पेते। तत्र वायुः श्लेष्मणा विबद्धमार्गस्तमेव श्लेष्माणमनेकधा भिन्दन् क्रमेण ग्रन्थिमालां कृच्छ्रपाकसाध्यां कफाशये संजनयति। उत्सन्नरक्तस्य वा प्रदूष्य रक्तं शिरास्नायुमांसत्वगाश्रितं ग्रन्थीनां मालां कुरुते। तीव्ररुजानां स्थूलानामणूनां वा दीर्घवृत्तरक्तानां तदुपतापाज्वरातिसारकासहिक्काश्वासशोष प्रमोहवैवर्ण्यारोचकाविपाक प्रसेकच्छर्दिर्मूर्च्छाङ्गभङ्ग निद्रारतिसदनाद्याः प्रादुर्भवन्त्युपद्रवाः। स एतैरुपद्रुतः सर्वकर्मणां विषयमतिपतितो विवर्जनीयो भवतीति ग्रन्थिविसर्पः। उपद्रवस्तु खलु रोगोत्तरकालजो रोगाश्रयो रोग एव स्थूलोऽणुर्वा रोगात् पश्चाज्जायत इति उपद्रवसंज्ञः। तत्र प्रधानो व्याधिः व्याधेर्गुणभूत उपद्रवः। तस्य प्रायः प्रधानप्रशमे प्रशमो भवति। स तु पीडाकरतरो भवति पश्चादुत्पद्यमानो व्याधिपरिक्लिष्टशरीरत्वात्। तस्मादुपद्रवं त्वरमाणोऽभिबाधेत। सर्वायतनसमुत्थं सर्वलिङ्गव्यापिनं सर्वधात्वनुसारिणमाशुकारिणं महात्ययिकमिति सन्निपातविसर्पमचिकित्स्यं विद्यात्। तत्र वातपित्तश्लेष्मनिमित्ता विसर्पास्त्रयः साध्या भवन्ति।
अग्निकर्दमाख्यौ पुनरनुपसृष्टे मर्मणि अनुपगते वा शिरास्नायुमांसक्लेदे साधारणक्रियाभिरुभावेवाभ्यस्यमानौ प्रशान्तिमापद्येयाताम् अनादरोपक्रान्तः पुनस्तयोरन्यतरो हन्याद्देहमाश्वेवाशी विषवत् तथा ग्रन्थिविसर्पमजातोपद्रवमारभेत चिकित्सितुम् उपद्रवोपद्रुतं त्वेनं परिहरेत् सन्निपातजन्तु सर्वधात्वनुसारित्वादाशुकारित्वाद्विरुद्धोपक्रमत्वाच्चासाध्यं विद्यात् तत्र साध्यानां साधनमनुव्याख्यास्यामः। लङ्घनोल्लेखने शस्ते तिक्तकानाय च सेवनं कफस्थानगते सामे रूक्षशीतैः प्रलेपयेत् पित्तस्थानगतेऽप्येतत् सामे कुर्याच्चिकित्सितं शोणितस्यावसेकै च विरेकै च विशेषतः मारुताशयसम्भूतेऽप्यादितः स्याद्विरूक्षणं रक्तपित्तान्वयेऽप्यादौ स्नेहनं न हितं मतम् वातोल्बणे तिक्तघृतं पैत्तिके च प्रशस्यते लघुदोषे महादोषे पैत्तिके स्याद्विरेचनम् न घृतं बहुदोषाय देयं यन्न विरेचयेत् तेन दोषो ह्युपष्टब्धस्त्वं मांसरुधिरं पचेत् तस्माद्विरेकमेवादौ शस्तं विद्याद्विसर्पिणः रुधिरस्यावसेकै च तद्यस्याश्रयसंज्ञितम् इति विसर्पनुत्प्रोक्तं समासेन चिकित्सितम् एतदेव पुनः सर्वं व्यासतः सम्प्रवक्ष्यते। मदनं मधुकं निम्बं वत्सकस्य फलानि च वमनं सम्प्रदातव्यं विसर्पे कफपित्तजे पटोलपिचुमर्दाभ्यां पिप्पल्या मदनेन च विसर्पे वमनं शस्तं तथा चेन्द्रयवैः सह यांश्च योगान् प्रवक्ष्यामि कल्पेषु कफपित्तिनां विसर्पिणां प्रयोज्यास्ते दोषनिर्हरणाः शिवाः मुस्तनिम्बपटोलानां चन्दनोत्पलयोरपि सारिवामलकोशीरमुस्तानां वा विचक्षणः कषायान् पाययेद्वैद्यः सिद्धान् विसर्पनाशनान् किराततिक्तकल्लोध्रै चन्दनं सदुरालभम् नागरं पद्मकीजल्कमुत्पलं सबिभीतकं मधुकं नागपुष्पै च दद्याद्विसर्पशान्तये प्रपौण्डरीकं मधुकं पद्मकीजल्कमुत्पलं नागपुष्पै च लोध्रै च तेनैव विधिना पिबेत् द्राक्षां पर्पटकं शुण्ठीं गुडूचीं धन्वयासकं निशापर्युषितं दद्यात् तृष्णाविसर्पशान्तये पटोलं पिचुमर्दै च दार्वीं कटुकरोहिणीं यष्ट्याह्वान् त्रायमाणाय च दद्याद्विसर्पशान्तये पटोलादिकषायं वा पिबेत् त्रिफलया सह मसूरविदलैर्युक्तं घृतमिश्रं प्रदापयेत् पटोलपत्रमुद्गानां रसमामलकस्य च पाययेत घृतोन्मिश्रं नरं विसर्पपीडितम् यच्च सर्पिर्महातिक्तं पित्तकुष्ठनिबर्हणं निर्दिष्टं तदपि प्राज्ञो दद्याद्विसर्पशान्तये त्रायमाणा घृतं सिद्धं गौल्मिके यदुदाहृतं विसर्पाणां प्रशान्त्यर्थं दद्यात् तदपि बुद्धिमान् त्रिवृच्चूर्णं समालोड्य सर्पिषा पयसापि वा घर्माम्बुना वा संयोज्य मृद्वीकानां रसेन वा विरेकार्थं प्रयोक्तव्यं सिद्धं विसर्पनाशनं त्रायमाणा श्रुतं वापि पयो दद्याद्विरेचनम् त्रिफलारससंयुक्तं सर्पिस्त्रिवृतया सह प्रयोक्तव्यं विरेकार्थं विसर्पज्वरनाशनम्
रसमामलकानां वा घृतमिश्रं प्रदापयेत् स एव गुरुकोष्ठाय त्रिवृच्चूर्णयुतो हितः। दोषे कोष्ठगते भूय एतत् कुर्यात् चिकित्सितम्। शाखादुष्टे तु रुधिरे रक्तमेवादितो हरेत् विषग्वातान्वितं रक्तं विषाणेन विनिर्हरेत् पित्तान्वितं जलौकोभिः कफान्वितमलाबुभिः यथासन्नं विकारस्य व्यधयेदाशुवासिरां त्वं मांसस्नायुसंक्लेदो रक्तक्लेदाद्धिजायते। अन्तःशरीरे संशुद्धे दोषे त्वं मांससंश्रिते आदितो वाल्पदोषाणां क्रिया बाह्या प्रवक्ष्यते। उदुम्बरत्वं मधुकं पद्मकींजल्कमुत्पलं नागपुष्पं प्रियङ्गुश्च प्रदेहः सघृतो हितः। न्यग्रोधपादास्तरुणाः कदलीगर्भसंयुताः बिसग्रन्थिश्च लेपः स्याच्छतधौतघृताप्लुतः। कालीयं मधुकं हेम वन्यैचन्दनपद्मकौ एलामृणालं फलिनी प्रलेपः स्याद्घृताप्लुतः। शाद्वलै च मृणालै च शङ्खैचन्दनमुत्पलं वेतसस्य च मूलानि प्रदेहः स्यात् सतण्डुलः। सारिवा पद्मकींजल्कमुशीरन्नीलमुत्पलं मञ्जिष्ठा चन्दनल्लोध्रमभया च प्रलेपनम्। नलदै च हरेणुश्च लोध्रं मधुकपद्मकौ दूर्वा सर्जरसश्चैव सघृतं स्यात् प्रलेपनम्। यावकाः सक्तवश्चैव सर्पिषा सह योजिताः प्रदेहो मधुकं वीरा सघृता यवसक्तवः। बलामुत्पलशालूकं वीरामगुरुचन्दनं कुर्यादालेपनं वैद्यो मृणालै च पिसान्वितम्। यवचूर्णं समधुकं सघृतं च प्रलेपनं हरेणवो मसूराश्च समुद्गाः श्वेतशालयः। पृथक् पृथक् प्रदेहाः स्युः सर्वे वा सर्पिषा सह पद्मिनीकर्दमः शीतो मौक्तिकं पिष्टमेव वा। शङ्खः प्रवालः शुक्तिर्वा गैरिकं वा घृताप्लुतं पृथगेते प्रदेहाश्च हिताज्ञेया विसर्पिणां। प्रपौण्डरीकं मधुकं बलाशालूकमुत्पलं न्यग्रोधपत्रदुग्धीके सघृतं स्यात् प्रलेपनं। बिसानि च मृणालै च सघृताश्च कशेरुकाः। शतावरी विदार्योश्च कन्दौ धौतघृताप्लुतौ शैवालन्नलमूलानि गोजिह्वा वृषकर्णिका। इन्द्राणि शाकं सघृतं शिरीषत्वग्बलाघृतं न्यग्रोधोदुम्बरप्लक्ष वेतसाश्वत्थपल्लवैः। त्वक्कल्कैर्बहुसर्पिर्भिः शीतैरालेपनं हितं प्रदेहाः सर्व एवैते वातपित्तोल्बणे शुभाः। सकफे तु प्रवक्ष्यामि प्रदेहानपरान् हितान् त्रिफलां पद्मकोशीरं समङ्गाङ्करवीरकम्। नलमूलान्यनन्तानि च प्रदेहमुपकल्पयेत् खदिरं सप्तपर्णै च मुस्तमारग्वधन्धवम्। कुरण्टकं देवदारु दद्यादालेपनं भिषक् आरग्वधस्य पत्राणि त्वचं श्लेष्मातकस्य च। इन्द्राणि शाकं काकाह्वां शिरीषकुसुमानि च शैवालन्नलमूलानि वीराङ्गन्धप्रियङ्गुकाम्। त्रिफलां मधुकं वीरां शिरीषकुसुमानि च प्रपौण्डरीकं ह्रीबेरन्दार्वी त्वं मधुकं बलाम्। पृथगालेपनं कुर्याद्द्वन्द्वशः सर्वशोऽपि वा प्रदेहाः सर्व एवैते देयाः स्वल्पघृताप्लुताः। वातपित्तोल्बणे ये तु प्रदेहास्ते घृताधिकाः
घृतेन शतधौतेन प्रदिह्यात् केवलेन वा घृतमण्डेन शीतेन पयसा मधुकाम्बुना पैञ्चवल्ककषायेण सेचयेच्छीतलेन वा वातासृक्पित्तबहुलं विसर्पं बहुशोऽभिषक् सेचनास्ते प्रदेहा ये त एव घृतसाधनाः ते चूर्णयोगा विसर्पव्रणानामवचूर्णनाः दूर्वास्वरससिद्धं च घृतं स्याद्व्रणरोपणम् दार्वीत्वं मधुकंलोध्रं केशरं चावचूर्णनं पटोलः पिचुमर्दश्च त्रिफला मधुकोत्पले एतत् प्रक्षालनं सर्पिर्व्रणचूर्णं प्रलेपनम् प्रदेहाः सर्व एवैते कर्तव्याः सम्प्रसादनाः क्षणे क्षणे प्रयोक्तव्याः पूर्वमुद्धृत्य लेपनम् अधावनोद्धृते पूर्वे प्रदेहा बहुशो घनाः देयाः प्रदेहाः कफजे पर्याधानोद्धृते घनाः त्रिभागाङ्गुष्ठमात्रः स्यात् प्रलेपः कल्कपेशितः नातिस्निग्धो न रूक्षश्च न पिण्डो न द्रवः समः न च पर्युषितं लेपं कदाचिदवचारयेत् न च तेनैव लेपेन पुनर्जातु प्रलेपयेत् क्लेदविसर्पशूलानि सोष्णाभावात् प्रवर्तयेत् लेपो ह्युपरि पट्टस्य कृतः स्वेदयति व्रणं स्वेदजाः पीडकास्तस्य कण्डूश्चैवोपजायते उपर्युपरि लेपस्य लेपो यद्यवचार्यते तानेव दोषान् जनयेत् पट्टस्योपरि यान् कृतः अतिस्निग्धोऽतिद्रवश्च लेपो यद्यवचार्यते त्वचि न श्लिष्यते सम्यक् न दोषं शमयत्यपि तन्वालिप्तं न कुर्वीत संशुष्को ह्यापुटायते न चौषधिरसो व्याधिं प्राप्नोत्यपि च शुष्यति तन्वालिप्तेन ये दोषास्तानेव जनयेद्भृशं संशुष्कः पीडयेद्व्याधिं निस्नेहो ह्यवचारितः अन्नपानानि वक्ष्यामि विसर्पाणान्निवृत्तये लङ्घितेभ्यो हितो मंथो रूक्षः स क्षौद्रशर्करः मधुरः किञ्चिदम्लो वा दाडिमामलकान्वितः स परूषकमृद्वीकः स खर्जूरः श्रुताम्बुना तर्पणैर्यवशालीनां सस्नेहा चावलेहिका जीर्णे पुराणशालीनायूषैर्भुञ्जीतभोजनम् मुद्गान् मसूरांश्चणकान् यूषार्थमुपकल्पयेत् अनम्लान् दाडिमाम्लान् वा पटोलामलकैः सह जाङ्गलानां च मांसानां रसांस्तस्योपकल्पयेत् रूक्षान् परूषकद्राक्षा दाडिमामलकान्वितान् रक्ताः श्वेता महाह्वाश्च शालयः षष्टिकैः सह भोजनार्थे प्रशस्यन्ते पुराणाः सुपरिसृताः यवगोधूमशालीनां सात्म्यान्येव प्रदापयेत् येषान्नात्युचितः शालिर्नरा ये च कफाधिकाः विदाहीन्यन्नपानानि विरुद्धं स्वपनं दिवा क्रोधव्यायामसूर्याग्निप्रवातांश्च विवर्जयेत् कुर्याच्चिकित्सितादस्माच्छीतप्रायाणि पैत्तिके रूक्षप्रायाणि कफजे स्नैहिकान्यनिलात्मके वातपित्तप्रशमनमग्निविसर्पणे हितं कफपित्तप्रशमनं प्रायः कर्दमसंज्ञिते रक्तपित्तोत्तरं दृष्ट्वा ग्रन्थिविसर्पमादितः रूक्षणैर्लङ्घनैः सेकैः प्रदेहैः पाञ्चवल्कलैः शिरामोक्षैर्जलौकोभिर्वमनैः सविरेचनैः घृतैः कषायतिक्तैश्च कालज्ञः समुपाचरेत् ऊर्ध्वं चाधश्च शुद्धाय रक्ते चाप्यवसेचिते
वातश्लेष्महरं कर्म ग्रन्थिविसर्पिणे हितम् उत्कारिकाभिरुष्णाभिरुपनाः प्रशस्यते स्निग्धाभिर्वेशवारैर्वा ग्रन्थिविसर्पशूलिनाम् दशमूलोपसिद्धेन तैलेनोष्णेन सेचयेत् कुष्ठतैलेन चोष्णेन पाक्यक्षारयुतेन च गोमूत्रैः पत्रनिर्यूहैरुष्णैर्वा परिषेचयेत् सुखोष्णया प्रदिह्याद्वा पिष्टया चाश्वगन्धया शुष्कमूलककल्केन नक्तमालत्वचापि वा बिभीतकत्वचां वापि कल्केनोष्णेन लेपयेत् बलान्नागबलां पथ्यां भूर्जग्रन्थिं बिभीतकं वंशपत्राण्यग्निमन्थं कुर्याद्ग्रन्थिप्रलेपनम् दन्तीचित्रकमूलत्वक् सुधार्कपयसी गुडः भल्लातकास्थिकासी संलेपो भिन्द्याच्चिलामपि बहिर्मार्गस्थितं ग्रन्थिं किं पुनः कफसम्भवं दीर्घकालस्थितं ग्रन्थिं भिन्द्याद्वा भेषजैरिमैः मूलकानां कुलत्थानायूषैः सक्षारदाडिमैः गोधूमान्नैर्यवान्नैर्वा ससीधुमधुशर्करैः सक्षौद्रैर्वारुणीमण्डैर्मातुलुङ्गरसान्वितैः त्रिफलायाः प्रयोगैश्च पिप्पलीक्षौद्रसंयुतैः मुस्तभल्लातशक्तूनां प्रयोगैर्माक्षिकस्य च देवदारुगुडूच्योश्च प्रयोगैर्गिरिजस्य च धूमैर्विरेकैः शिरसः पूर्वोक्तैर्गुल्मभेदनैः अयोलवणपाषाण हेमताम्रप्रपीडनैः आभिः क्रियाभिः सिद्धाभिर्विविधाभिर्बलिस्थिरः ग्रन्थिः पाषाणकठिनो यदा नैवोपशाम्यति अथास्य दाहः क्षारेण शरैर्हेम्नाथवाहितः पाकिभिः पाचयित्वा वा पाटयित्वा समुद्धरेत् मोक्षयेद् बहुशश्चास्य रक्तमुत्क्लेशमागतं पुनश्चापहृते रक्ते वातश्लेष्मजिदौषधम् धूमो विरेकः शिरसः स्वेदनं परिमर्दनम् अप्रशाम्यति दोषे च पाचनं वा प्रशस्यते प्रक्लिन्नन् दाहपाकाभ्यां भिषक्शोधनरोपणैः बाह्यैश्चाभ्यन्तरैश्चैव व्रणवत्समुपाचरेत् कम्पिल्लकं विडङ्गानि दार्वीङ्कारैजकं फलं पिष्ट्वा तैलं विपक्तव्यं ग्रन्थिव्रणचिकित्सितम् द्विव्रणीयोपदिष्टेन कर्मणा चाप्युपाचरेत् देशकालविभागज्ञो व्रणान् विसर्पजान् बुधः इति ग्रन्थिविसर्पचिकित्सा य एव विधिरुद्दिष्टो ग्रन्थीनां विनिवृत्तये स एव गलगण्डानां कफजानां निवृत्तये गलगण्डास्तु वातोत्था ये कफानुगता नृणां घृतक्षीरकषायाणामभ्यासान्न भवन्ति ते यानि होक्तानि कर्माणि विसर्पाणान्निवृत्तये एकतस्तानि सर्वाणि रक्तमोक्षणमेकतः विसर्पो न ह्यसंसृष्टो रक्तपित्तेन जायते तस्मात् साधारणं सर्वमुक्तमेतच्चिकित्सितम् विशेषो दोषवैषम्यान्न च नोक्तः समासतः समासव्यासनिर्दिष्टां क्रियां विद्वान् उपाचरेत् तत्र श्लोकाः निरुक्तन्नामभेदाश्च दोषा दूष्याणि हेतवः आश्रयो मार्गतश्चैव विसर्पगुरुलाघवम् लिङ्गान्युपद्रवा ये च यल्लक्षण उपद्रवः साध्यत्वं न च साध्यानां साधनै च यथाक्रमम् इति पिप्रक्षवे सिद्धिमग्निवेशाय धीमते
पुनर्वसुरुवाचेदं विसर्पाणाय चिकित्सितम्। इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते चिकित्सास्थाने विसर्पचिकित्सितं नाम 21ोऽध्यायः।